Hare Krishna. We are learning Mukundamala Stotram by Kulasekara Alvar. We have completed 19 verses. Today we will learn from the 20th verse onwards. Repeat after me. Jivve Jivve Kirtaya Kirtaya Keshavam Keshavam Muraripum Muraripum Chetaha Chetaha Bhaja Bhaja Sridharam Sridharam Pani Dvandva Panidvanda Samarchaya Samarchaya Achyuta Kathaha Achyuta Kadaha Shrotradvaya Tradvaya Tvam Shrunu Tvam Shrunu Krishnam Krishnam Lokaya Lokaya Lochanadvaya Lochanadvaya Harehe Harehi Gacha Gacha Angri Yugma Angri Yugma और नीचे करना माता जी आलयम जिघ्र घ्राण मुकुंद पाद तुलसीम मूर्धन नाम अधोक्षजम लाइन बाय लाइन देखेंगे जिह्वे कीर्तय केशवम मुररिपुम चेतो भज श्रीधरम जिह्वे कीर्तय केशवं मुररिपुं भज श्रीधरम्. Each line we will repeat twice since the line is big. जिह्वे कीर्तय केशवम मुररिपुम चेतो भज श्रीधरम. जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम्. पाणि द्वन्द्व समर्चयाच्युत कथा श्रोत्रद्वय त्वं शृणु. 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 कृष्णं लोकय लोचनद्वय हरेर् गच्छाङ्घ्रि युग्मालयम्. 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 जिघ्रघ्राण मुकुंद पाद तुलसीं मूर्धन नमादोक्षजम्. जिघ्रघ्राण मुकुंद तुलसीं मूर्धन नमादोक्षजम्. जिघ्रघ्राण मुकुंद पाद तुलसीं मूर्धन नमादोक्षजम्.
जिघ्राणमुकुन्दपादतुलसीं दो लाइन एक साथ। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्व समर्चयाच्युत तथा श्रोत्रद्वयत्वं शृणु। जिह्वे कीर्तय केशवं मुररिपुं श्रीधरं पाणिद्वन्द्वमर्चयाच्युत श्रोत्रद्वयत्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राण मुकुंद पाद तुलसीं मूर्धन्यमादोक्षजम्। कृष्णं लोकयलोचनद्वयो हरेर्गच्छाङ्घ्रियुग्मालयं जिघ्रघ्राणमुकुन्दपादतुलसीं पूरा श्लोक ध्यान से सुनकर दोहराना। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्व समर्चाच्युत कथा श्रोत्रद्वयं त्वं शृणु। कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राण मुकुंद पाद तुलसीं मूर्धन्यमादोक्षजम्। जिह्वे कीर्तय केशवं मुररिपुं भज श्रीधरं मूर्धन्यमादोक्षजम्। Let us see the translation. O tongue, praise the glories of Lord Keshava. O mind, worship the enemy of Mura. O hands, serve the Lord of Shri. O ears, hear the topics of Lord Achyuta. O eyes, gaze upon Shri Krishna. O feet, go to the temple of Lord Hari. O nose, smell the tulsi buds on Lord Mukunda's feet. O head, bow down to Lord Adhokshaja. Beautiful, engage all the parts of the body for Krishna. करके बहुत ही सुंदर श्लोक लिखा है कुलशेखर आಳ್वा. Let us learn line by line. जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् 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 पाणिद्वन्द्व समर्चयाच्युत कथा श्रोत्रद्वयत्वं शृणु. पाणिद्वन्द्व समर्चयाच्युत कथा श्रोत्रद्वयत्वं शृणु. कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम्
कृष्णं लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् कृष्णं लोकयालोचन लोकयालोचनद्वय हरेरङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धान्नमो नमाधोक्षजम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमादोक्षजम् जिघ्रघ्राणमुकुन्दपादतुलसी मूर्धन्यमादोक्षजम् दो लाइन जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् समर्चयाच्युत कथा श्रोत्रद्वय त्वं शृणु जिह्वे कीर्तया केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चया अच्युत कथा श्रोत्रद्वयं शृणु जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युत कथा श्रोत्र द्वयत्वं शृणु कृष्णं लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमादोक्षजम् कृष्णं लोकयालोचनवया हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्यमादोक्षजम् कृष्णं लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् लोकयालोचनद्वया हरेर्गच्छाङ्घ्रियुग्मालयम् पूरा श्लोक अच्छे से सुनकर दोहराना। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युत कथा श्रोत्रद्वय त्वं शृणु कृष्णं लोकयलोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिघ्रघ्राणमुकुन्दपादतुलसीं मूर्धन्नमाधोक्षजम् मूर्धन्यमादोक्षजम् नमोदोक्षजम्
और एक बार। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युत कथा श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिग्रग्राण मुकुंद पाद तुलसीं मूर्धन्यमाधोक्षजम् जीवे केशवं केशवं चेतो मुररिपुं चेतो भजानीधरम् भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युतकथा शृणु श्रोत्रद्वयत्वं शृणु नम कृष्णं लोकया कृष्णं लोकय लोचनद्वयहरेर्गच्छाङ्घ्रियुग्मालयम् मूर्धन्यमाधोक्षजम् वर्स नंबर 21 आम्नाय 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 अभ्यसनानि अभ्यसनानि अरण्य अरण्य रुदितं रुदितं वेद वेद व्रतानि व्रतानि अनु अहम् अनु अहं अहं मेधः मेधः छेद छेद फलानि फलानि पूर्तविधयः पूर्तविधयः सर्वं शरदं कृतं कुतं भस्मनि भस्मनि तीर्थानां तीर्थानाम् अवगाहनानि अवगाहनानि च गज च गज स्नानं स्नानं विना विना यत्पद यत्पद द्वन्द्व द्वन्द्व अम्भोरुह ऊरुहा संस्मृतिं संस्मृतिं विजयते विजयति देवः देवः सः कः नारायणः नारायणाः आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् आम्नायाभ्यासनान्यरुदितं वेदव्रतान्यहम् फर्स्ट लाइन को ही दो पार्ट में बोल रहा हूँ, थोड़ा और भी टफ है इसलिए। आम्नायाभ्यसनान्यरण्यरुदितं आम्नायाभ्यासनान्यरण्यरुदितं आम्नायाभ्यसनान्यरण्यरुदितं आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् वेदव्रतान्यहम् वेदव्रतान्यन्वहम् वेदव्रतान्यहम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् आम्नायाभ्यसनान्यरण्यरुदितं आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम्
दान्या धशनान्य हरन्तरुदितां वेदव्रतान्यान्य अहम् मेधश्छेद फलानि पूर्त विधय सर्वहुतं भस्मनि फलानि पूर्तविधया सर्वभूतभस्मानि मेधश्छेद फलानि पूर्त विधय सर्वं हुतं भस्मनि फलानि पूर्तविधया सर्वभूतभस्मानि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद फलानि दशस्नानं विना तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद अवगहनानि दशस्नानं विना द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवस नारायणः नारायणाः द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवस नारायणः द्वन्द्वाम्भोरुह स्मृतिं विजयते देवश्च नारायणः दो लाइन आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेधश्चेद फलानि पूर्त विधय सर्वं हुतं भस्मनि हरन्तरुदितं वेदव्रतान्यहम् फलानि पूर्तविधया सर्वभूतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवस नारायणः अवगहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह देवश्च नारायणाः पूरा श्लोक आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेधश्छेद फलानि पूर्त विधय सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवस्य नारायणः भजदान्य अरण्यरुदितं वेदव्रतान्यन्यहम् वेदश्चेतान् फलानि पूर्वविधयः सर्वभूतं भस्मानम् अवगहनानि च गजस्नानं विना गन्धाम्भोरुह स्मृतिं विजयते देवश्च Translation. All glories to Lord Narayana. Without remembrance of his lotus feet, recitation of scripture is merely crying in the wilderness. Regular observance of severe vows enjoined in the Vedas is no more than a way to lose weight. Execution of prescribed pious duties is like pouring oblations onto ashes.
and bathing at various holy sites is no better than elephant's bath. Line by line, singing it. आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधयः सर्वं हुतं भस्मनि मेदश्छेदफलानि पूर्तविधयः सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्बोर्ह संस्मृतिं विजयते देवः स नारायणः द्वन्द्वाम्भोर्ह संस्मृतिं विजयते देवः स नारायणः दो लाइन आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते देवः स नारायणः तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्भोरुह संस्मृतिं विजयते
देवः स नारायणः ईशानामवगाहनानि च गजस्नानं विना गन्धर्वोरुह संस्मृतिं विजयते देवः स नारायणः पूरा श्लोक आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्बोरुह संस्मृतिं विजयते देवः स नारायणः आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदच्छेदफलानि पूर्तविधय सर्वं तीर्थानामवगाहनानि च गजस्नानं विना यत्पदद्वन्द्वाम्बोरुह संस्मृतिं विजयते नारायणः विजयते देवः स नारायणः One more time. आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्बोरुह संस्मृतिं विजयते देवः स नारायणः आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि तीर्थानामवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्बोरुह संस्मृतिं विजयते देवः स नारायणः देवः स नारायणः। आज सीखा हुआ दोनों श्लोक मेरे से पारायण होगा, ध्यान से सिर्फ सुनना। सूत्र नंबर 20 and 21। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरम् पाणिद्वन्द्वसमर्चयाच्युत कथा श्रोत्रद्वयत्वं शृणु कृष्णं लोकय लोचनद्वय हरेर्गच्छाङ्घ्रियुग्मालयम् जिग्रग्राण मुकुन्द पाद तुलसी मूर्धन्नामधोक्षजम्। आम्नायाभ्यसनान्यरण्यरुदितं वेदव्रतान्यन्वहम् मेदश्छेदफलानि पूर्तविधय सर्वं हुतं भस्मनि तीर्थानाम् अवगाहनानि च गजस्नानं विना यत्पद द्वन्द्वाम्बोरुह संस्मृतिं विजयते देवः स नारायणः। Repeat after me. Hare Krishna, Krishna Krishna, Hare Hare, हरे कृष्णा कृष्ण कृष्ण हरे हरे Hare Rama, Rama Rama, Hare Hare, हरे हरे राम राम हरे हरे राम राम